हरि ओम। नमो नमः। अहम निशांत मिश्रः, स्नायु रोग चिकित्सकः, मस्तिष्क विज्ञानस्य अनुसंधानकर्ता च अस्मि। अद्य अहम भारतीय ज्ञान परंपरायाः आधुनिक मस्तिष्क विज्ञाने संभावित योगदानस्य विषये किंचित् निवेदयितुम् इच्छामि। मम मुख्यः प्रश्नः अस्ति, किं भारतस्य दीर्घकालीनाः ज्ञान परंपराः मानव मस्तिष्कस्य वैज्ञानिक अध्ययनाय नूतनान् प्रश्नान् जनयितुं शक्नुवन्ति। आदौ एक सीमा स्पष्टतया वक्तव्या। मम उद्देश्यः नास्ति यत् प्राचीन ग्रन्थेषु आधुनिकं मस्तिष्क विज्ञानं पूर्वमेव विद्यमानम् आसीत् इति सिद्धं क्रियेत्। नापि मम उद्देश्यः अस्ति यत् मस्तिष्क चित्रेण कस्यचित् दर्शन परंपरायाः सत्यता प्रमाणीकर्तुं शक्यते। ऐतिहासिकाः, दार्शनिकाः च अवधारणाः आधुनिकै न्यूरल मैकेनिज्म इत्यादिभिः सह प्रत्यक्षतया समीकर्तुं न शक्यन्ते। किन्तु भारतीय ज्ञान परंपरासु अनेकाः जनाः बाल्यकालादारभ्य बहूनि वर्षाणि, कदाचित् संपूर्ण जीवनं विशिष्ट प्रकारस्य मानसिकं, भाषिकं, बौद्धिकं वा प्रशिक्षणं कुर्वन्ति। एतादृशानां जनानाम् अध्ययनं मानव मस्तिष्कस्य सामर्थ्यं, परिवर्तनशीलता च ज्ञातुं साहाय्यं कर्तुं शक्नोति। आधुनिके मस्तिष्क विज्ञाने अधिकांशाः प्रशिक्षणाध्ययनः कतिपयानि दिनानि, सप्ताहान्, मासान् वा यावत् भवन्ति। किन्तु मानवस्य वास्तविक जीवने प्रशिक्षणं 10 वर्षाणि, 20 वर्षाणि, 50 वर्षाणि वा यावत् भवितुं शक्नोति। अतः दीर्घकालीन मानसिक प्रशिक्षणस्य अध्ययनम् अत्यन्तम् आवश्यकम् अस्ति। प्रथमम् उदाहरणं वेदपाठिनः। वेदाध्ययने केवलं मन्त्रस्मरणं न भवति, तत्र शुद्धोच्चारणम् अस्ति, सूक्ष्मश्रवणं विवेकः अस्ति, दीर्घशब्दक्रमाणां स्मरणम् अस्ति, पुनः पुनः स्मरणात् उद्धरणम् अस्ति, दोष परिज्ञानम् अस्ति, गुरुणा दोष संशोधनम् अस्ति। केषुचित् पाठ प्रकारेषु ज्ञात शब्द क्रमस्य विविधरीत्या पुनर्संयोजनमपि भवति। अतः प्रश्नाः उत्पद्यन्ते, दीर्घकालीन वेदाध्ययनं श्रवण प्रक्रिया कथं प्रभावितं करोति? क्रमाधिगमः कथं परिवर्तते? स्मृतेः स्थिरीकरणं कथं भवति? दोष परिज्ञानस्य प्रक्रिया कथं विकसितं भवति? एते प्रश्नाः प्रयोगैः परीक्षितुं शक्यन्ते। किन्तु यदि वेदपाठिनः मस्तिष्के अन्येभ्यः जनेभ्यः किञ्चित् भेदः दृश्यते, तर्हि तेन कारणता न सिद्ध्यति। अतः दीर्घकालीनानि प्रोस्पेक्टिव तथा लॉन्जिट्यूडिनल अध्ययनानि आवश्यकानि। द्वितीय उदाहरणं संस्कृत व्याकरणस्य विद्वांसः। दीर्घकालीन व्याकरण अध्ययने ध्वनि विचारः, रूप विश्लेषणं, नियमाः, नियमक्रमः, अपवादः, व्युत्पत्तिः, अर्थविचारः, स्मरणं, तर्कः, शास्त्रार्थश्च सन्ति। अत्र वैज्ञानिकः प्रश्नः नास्ति, संस्कृत भाषा सर्वश्रेष्ठा वैज्ञानिक भाषा अस्ति वा? वैज्ञानिक प्रश्नः अस्ति, दीर्घकाल जटिल नियम व्यवस्थायाः अध्ययनं मानव संज्ञानं, मस्तिष्क संघटनं च कथं प्रभावितं करोति? अस्य अध्ययनार्थं संस्कृत व्याकरण विद्वांसः
भाषा वैज्ञानिकैः गणितज्ञैः संगणक कार्यक्रम निर्मातृभिः बहुभाषा विद्विष सह तुलनीयाः। अवधान परंपरा तृतीयम् उदाहरणम् अवधानम् अवधानी एकस्मिन् समय अनेकान् प्रश्नान् अपूर्ण कार्याणि भाषिक नियमान् व्यवधानानि स्मरणीय विषयांश धारयति। अत्र केवलम् अवधानिनः स्मृतिः अद्भुतः अस्ति इति वक्तुं न पर्याप्तम्। वैज्ञानिकेन पृष्टव्यं किं कार्यस्मृतिं कारणं, किं खण्डीकरण नीति, किं प्रस्पेक्टिव मेमोरी, किं ध्यानस्य समयाविभाजनं, किं व्यवधान नियन्त्रणं, किं स्वसंज्ञान निरीक्षणम्। एतानि पृथक् पृथक् परीक्षितुं शक्यन्ते। ईईजी, एमईजी, नेत्र गति मापनम, पुतली विस्तार मापनम, गणनात्मक प्रतिमानानि च उपयोक्तुं शक्यन्ते। ध्यान परंपरा चतुर्थम उदाहरणम ध्यान परंपरा सर्वा ध्यान पद्धतयः समानाः न सन्ति। सर्वाः ध्यान पद्धतयः समाना न सन्ति। धारणा एका प्रक्रिया, एकाग्र ध्यानम अन्यत्, साक्षी भावेन निरीक्षणम अन्यत्, मंत्र जपः अन्यः, प्राणायामः अन्यः, आत्मविचारः अन्यः। अतः वैज्ञानिकः प्रश्नः न भवेत् ध्यानं मस्तिष्कं परिवर्तयति वा, अपितु का साधना, कम मानसिकं शारीरिकं वा तंत्रं, केषु जनेषु कासु परिस्थितिषु कियत् कालं प्रभावितं करोति। एषः अधिकः स्पष्टः वैज्ञानिकः प्रश्नः अस्ति। आजीवन विद्वता वृद्धावस्था च पंचतम उदाहरणम् आजीवन विद्वांसः। केचन विद्वांसः संपूर्ण जीवनं पठन्ति, पाठयन्ति, स्मरन्ति, लिखन्ति, शास्त्रार्थं कुर्वन्ति, अनेका भाषा प्रयुञ्जते, समाजेन शिष्यैश्च सह सम्बद्धाः भवन्ति। किं दीर्घकालीन बौद्धिक सक्रियता वृद्धावस्थायां संज्ञानात्मक सामर्थ्यस्य संरक्षणेन सम्बद्धा अस्ति। किं कॉग्निटिव रिजर्व इत्यस्य विकासे एतस्य योगदानम् अस्ति। एतेषां प्रश्नानाम् उत्तरार्थम् अन्यैः आजीवन विद्विधि अध्यापकैः, संगीतज्ञैः, बहुभाषा विद्वांश्च तुलना आवश्यकी। विज्ञान पर्यन्तं मार्गः कथं परंपरागत प्रथा वैज्ञानिक अनुसंधानस्य विषयः भवेत्। प्रथमं प्रथाया सम्यक् वर्णनं करणीयम्। द्वितीयं संभावित मानसिक प्रक्रियाः ज्ञातव्याः। तृतीयं जटिल कार्यं लघुषु मापनीय कार्येषु विभाजनीयम्। चतुर्थं उचित तुलना समूहाः चयनीयाः। पंचमं परस्पर विरोधिनः परीक्षण योग्याः परिकल्पनाः निर्मातव्याः। षष्ठं व्यवहार मापनम, ईईजी, एमईजी, एमआरआई, शरीर क्रिया मापनम, निद्रा मापनम, गणनात्मक प्रतिमानानि च आवश्यकतानुसार प्रयोजनीयानि। सप्तमं दीर्घकालीनानि भविनी हस्तक्षेपात्मकानि च अध्ययनानि करणीयानि। अष्टम अन्यैः अनुसंधानकर्तृभिः स्वतंत्र पुनरावृत्तिः करणीयाः। अनन्तः परीक्षितव्यं किं प्राप्तं ज्ञानं केवलं तस्याः परंपरायाः विषये अस्ति उत मानव मस्तिष्कस्य सामान्यं सिद्धान्तं प्रकाशयति। भारतीय ज्ञान परंपराः न अंधतया महिमा मंडनीयाः, न च अध्ययनं विना तिरस्करणीयाः, न च अध्ययनं विना तिरस्करणीयाः। ता वैज्ञानिकरीत्या अध्येतव्याः। ऐतिहासिक संकल्पनाः न्यूरल मेकानिजम्स न सन्ति। मस्तिष्क चित्राणि दर्शनस्य सत्यतां न प्रमाणयन्ति। एककालिक भेदाः कारणतां न सिद्ध्यन्ति। सांस्कृतिक
महत्वं कास्यचित् परिकल्पनाया वैज्ञानिक परीक्षणात् मुक्तिं न ददाति। किंतु यदि वयं कठोरां वैज्ञानिक पद्धतिम् अनुसरामः, यदि वयं परंपराणां सम्यक् अध्ययनं कुर्मः, यदि वयं योग्य प्रश्नान् पृच्छामः, यदि दीर्घकालीनान् अध्ययन समूहान् निर्ममः, यदि निष्फलानि परिणामान्यापि प्रकाशयामः, यदि स्वतंत्र पुनरावृत्तिं प्रोत्साहयामः, तर्हि भारतीय ज्ञान परंपराः मानव मस्तिष्क विज्ञानस्य नूतन अनुसंधानाय महत्वपूर्ण द्वारम् उद्घाटयितुं शक्नुवन्ति। अस्माकम् उद्देश्यं भारतीय परंपराणां पृथक् मस्तिष्क विज्ञान निर्माणं नास्ति। भारतीय ज्ञान परंपराभ्यः प्रेरणां गृहीत्वा मानव मस्तिष्कस्य अधिकं व्यापकं विज्ञानं निर्मातुम् अस्माकं प्रयत्नः भवेत्। धन्यवादः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। हरि ओम्।